सत्यमेवेश्वरो लोके सत्ये धर्मः सदाश्रितः सत्यमूलनि सर्वाणि सत्यान्नास्ति परं पदम्। एवमेव भारतीय संस्कृतेः अभिज्ञाननिहिता संस्कृत भाषापि अस्मत्कृते सत्यस्वरूपा। संस्कृत भाषां विनापि कथं कल्प्यते। संस्कृत भाषैव ज्ञानप्रदीपिका प्राचीनतमा न्यासरूपा भारतम् अलङ्करोति विश्वगुरुपदे। मे संस्कृतानुरागिणः श्रोतृजनाः संस्कृत भाषायामेव निहितां संस्कृत साप्ताहिकी वार्तां निध्याय उपस्थितास्मि। कार्यक्रमस्यास्य उद्घोषिका निधिः तिवारी। सर्वेभ्यो प्रणमाञ्जलिं समर्पयामि। संस्कृत भाषा जिज्ञासवः श्रोतारः सम्प्रति प्रचलामः अस्य अङ्कस्य प्रथमं चरणं प्रति सुभाषितं क्रमं प्रति। अर्थवादः क्रमोऽयं प्रस्तूयते मम सहयोगी रूपलाल शर्मा। शुश्रूषा श्रवणं चैव ग्रहणं धारणं तथा उहापोहोऽर्थविज्ञानं तत्त्वज्ञानं च धीगुणाः। उचितं प्रख्यापितं भवता भवते धन्यवादाश्च। संस्कृतेन विना संगीतस्य का स्थितिः। सामवेदे सन्निहिता समावेशिता च संगीतस्य उपस्थितिः वयं जानीमः। तथैव सप्तस्वरैः सुप्रयुक्तं संगीतयुक्तमेव श्लोकं गायति अस्माकं समकक्षः नरेन्द्रदत्त सीमवालः। नागेन्द्रहाराय त्रिलोचनाय अस्माङ्गरागाय महेश्वराय नित्याय शुद्धाय दिगम्बराय तस्मै नकाराय नमः शिवाय नमः शिवाय नमः शिवाय नमः शिवाय ॐ नमः शिवाय। हृदयाह्लादकं गीतमेतत् शोभनं गीतं भवता। भो मे संस्कृत सेवकाः अधुना वेला आगता साप्ताहिकी वार्तायाः। वार्तेयं कथ्यते अस्माकं सहयोगिनया सुषमा शर्मणा। तावत् शृण्मः इमां वार्ताम्। प्रधानमन्त्रिणा नरेन्द्र मोदिना दक्षिण अफ्रीकायाः द्विदिवसीया सुसफला यात्रां विधाय ग्रीस देशं सम्प्राप्तः। तत्र प्रधानमन्त्रिणः स्वागतं पारम्परिकरीत्या सञ्जातम्। तत्र असौ ग्रीस देशीय प्रधानमन्त्रिणः किरियाको वर्यस्य निमन्त्रणे सम्प्राप्तः। चन्द्रयान तृतीय रोवर प्रज्ञान इति नामधेयस्य प्रक्षेपास्त्रस्य सञ्चालनं प्रारब्धम् इति प्रतिपादितम् इसरो इति भारतीय अन्तरिक्ष अनुसन्धान संघटनेन। B20 सम्मेलनं भारत 23-उत्तर-2000 वर्षे अद्य नवदिल्ल्यां प्रारब्धम्। हिमाचल प्रदेशे सक्रिय प्राग्रिट् कारणात् कालांशनान्तरं वर्षा वर्षति। राज्य आपदा प्रबन्धन प्राधिकरणानुसारेण गत 24 होरासु राज्यस्य विभिन्न जनपदेषु 90-शताधिक गृहाणि पूर्णतया क्षतिग्रस्तानि। तत्र नदीनां जलस्तरं संकटचिह्नमतिक्रम्य प्रवहति। भारतदेशस्य HS प्रणोय विश्वस्य बैडमिण्टन चैम्पियनशिप प्रतियोगितायां पुरुष एकल उपान्त्यचक्रे सम्प्राप्तः। लैण्डर विक्रमात् निष्कास्य रोवर चन्द्रयानस्य सतहे परिभ्रमति। समत्वगुणयुक्ताः मे प्रियश्रोतारः भवतां ज्ञानं सबलीकर्तुम् आगतः ज्ञानविज्ञानक्रमः कार्यक्रमस्यास्य उपक्रमेऽस्मिन् अस्मान् प्रेरयन्ति राजस्थानस्थस्य संस्कृत शिक्षा विभागस्य निदेशकाः डॉक्टर भास्कर शर्मा श्रोत्रियवर्याः। तैः सह चर्चां साधयति मम सहयोगी सुरेश चन्द्र शर्मा। प्रियाः श्रोत्रियवर्याः, यथा भवन्तः सर्वे जानन्ति यत् श्रावणमासस्य श्रावणी पूर्णिमायां रक्षासूत्रबन्धन पर्व अथ संस्कृत दिवसः अपि अशेषे हि देशे समाचर्यते।
अथ एषः सप्ताहः अस्माकं देशे संस्कृतसप्ताहरूपेण समनुष्ठीयते यत्र संस्कृतानुरागिभिः संस्कृतविद्वद्भिश्च नैकेषां कार्यक्रमाणाम् आयोजनं क्रियते। अतीव हर्षस्य विषयः यत् श्रावणी पूर्णिमा, संस्कृत दिवस, संस्कृत सप्ताह इत्येतेषां समेषां विषये संवादाय आकाशवाण्याम् अद्य अस्माभिः सह विराजन्ते राजस्थान प्रदेशे संस्कृत शिक्षा विभागे निदेशक पदासीनाः डॉक्टर भास्कर शर्मा श्रोत्रिय वर्याः। श्रोत्रिय महाभागानाम् आकाशवाणी पक्षतः अहं सुरेश चंद्र शर्मा हार्दिकम् अभिनन्दनं स्वागतं च करोमि। आकाशवाण्यां सर्वेषां महानुभावानां कृते स्वागतवचोभिः सह नमस्कारः। श्रोत्रियवर्याः संवाद प्रभागेऽस्मिन् प्रथमः प्रश्नः यत् नक्षत्रेषु श्रवण नक्षत्रस्य किं वैशिष्ट्यम् अथ श्रवण नक्षत्रयुतायां श्रावणी पूर्णिमायाम् उपारम्भ संस्कारादीनां किं महत्वम् कृपया एतद्विषये शास्त्रीयवचोभिः अस्मान् उपकुर्वन्तु। वयं जानीम एव यत् भारतीयमासाः नक्षत्राणि अनुसृत्य प्रचलन्ति। नक्षत्रेषु श्रवणनक्षत्रस्य विशिष्टमहत्वम् अस्मिन् नक्षत्रे सूर्यस्य आगमनं वैदिकपरम्परायां विशिष्टं मन्यते। नैमित्तिककर्मणाम् आरम्भः श्रावणात् करणीय इति वैदिका वदन्ति। श्रावणो मासः सम्पूर्ण एव पुण्यावः शिवोपासनायै प्रसिद्धः। तथापि पूर्णिमातिथि नक्षत्रेषु भास्कर इव मासेऽस्मिन् विशिष्ट पुण्यप्रदा। विष्णुधर्मोत्तरे लिखितमपि सम्प्राप्ते श्रावणे मासी पौर्णमास्यां दिनोदये स्नानं कुर्वीतमतिमान् श्रुति स्मृति विधानतः ततो देवान् पितॄंश्चैव तर्पयेत् परमाम्भसा उपाकर्मादिकं प्रोक्तं ऋषीणां चैव तर्पणम्। अत्र उपाकर्म संस्कारः श्रावणस्य पूर्णिमायां श्रवणे हस्ते वा कार्यः इति प्रश्नः। तत्र उपाक्रियते प्रारभ्यते वेदाध्ययनं येन कर्मणा तदुपाकरणं नाम कर्म विशेषो विद्या संस्कारः। उपाकर्म नाम स्वाध्याय रूप वेद पाठारंभः। पुराकाले श्रावणी पूर्णिमा तिथित एव वेदस्याध्ययनं जातमासीत्। अद्यतने अपि युगे भारतीय संस्कृति संपुष्ट संस्थाः वेदारंभ कालं श्रावणी पूर्णिमामेव स्वीकुर्वन्ति। अतएव संस्कृतस्य संस्कृतेश्च प्रतिष्ठां मत्वा भारत सर्वकारेण दिवसोऽयं संस्कृत दिवस रूपेण समुद्घोषितः। अस्माभिः श्रावणी पूर्णिमा दिवसः संस्कृत दिवस रूपेण सोल्लासं सोत्साहं च मन्यते। विद्वत् महोदयाः सम्प्रति प्रश्नः यत् श्रावणी पूर्णिमायां संस्कृत दिवसे के कार्यक्रमाः समनुष्ठीयन्ते अथ यथा राजस्थान प्रदेशे संस्कृत शिक्षा विभागे भवन्तः निदेशक पदं निभालयन्ति तत्र कथं संस्कृत दिवसः समाचर्यते कृपया ज्ञापयन्तु। संस्कृत भाषा भारतस्य संस्कृतेः सभ्यतायाश्च प्राणभूता भाषा वर्तते। श्रावणी पूर्णिमायां सम्पूर्ण देशे संस्कृत दिवसमुपलक्ष्य नैके कार्यक्रमा भवन्ति। परं राजस्थानस्य अस्मिन् क्षेत्रे विशिष्टं महत्वं यतोहि स्वतन्त्र भारते सर्वप्रथमम् अस्मिन्नेव प्रदेशे संस्कृत शिक्षा निदेशालयः संस्थापितः। संस्कृताय उर्वरा भूमि प्रदेशोऽयम् अद्य अत्र 2,000 विद्यालयाः 51 संस्कृत महाविद्यालयाश्च सन्ति। लक्षाधिकं छात्रा इतः शिक्षां प्राप्य विविध क्षेत्रेषु स्वप्रतिभां प्रदर्शयन्ति। अत्र एका महनीय परम्परा यत् श्रावणी पूर्णिमामालक्ष्य प्रतिवर्षं संस्कृत दिवसावसरे राज्यस्तरीय विद्वत् सम्मान समारोह आयोज्यते। समारोहेऽस्मिन् विदुषां सम्मानपुरस्सरं प्रतिभावतां मेधाविनां छात्राणां च कृते पुरस्कारः प्रदीयते।
संस्कृतशिखरसाधनायै 1,00,000 सह सम्मानपत्रेण अपि सत्क्रियते एको विद्वान्। संस्कृतसाधनायै 2 विदुषोः 50,000 मुद्रात्मकेन सह प्रशस्तिपत्रेण भवति सम्मानः। इत्थं विद्वद्भ्यो विद्वत्सम्मानः, युवविद्वद्भ्यो युवप्रतिभापुरस्कारश्च प्रतीयते। विश्वविद्यालयस्तरेषु च परीक्षासु श्रेष्ठाङ्क लब्धवतां छात्राणां कृते अपि दीयन्ते पुरस्काराः। अस्मिन् अवसरे संस्कृतविद्यालयेषु महाविद्यालयेषु च सांस्कृतिककार्यक्रमाः भवन्ति। नूनमेव दिवसोऽयं पर्वत्वेन आयोज्यते। सुरवाणीं जनवाणीं कर्तुं वयं सदैव प्रयासं कुर्मः। श्रोत्रिय महोदयाः, श्रावणी पूर्णिमायां रक्षासूत्र बन्धन पर्व अपि भारतदेशे सोल्लासेन समाचर्यते। तर्हि ज्ञातुमिच्छामः रक्षासूत्र बन्धन पर्वणः वैज्ञानिकं, शास्त्रीयं, पारम्परिकं च महत्त्वम्। रक्षासूत्र बन्धन पर्वणि भवतां शुभाशीर्वचोभिः अस्मान् उपकुर्वन्तु। श्रावणी पूर्णिमा दिने रक्षासूत्रबन्धनस्य अपि महती परम्परा। शास्त्रानुगुणं रक्षासूत्रबन्धनं क्रियते, तदा तेन सर्वेषां रोगाणां नाशः, अशुभानां हानिश्च भवति। रक्षापोटलिकायां संस्थापितानि सर्वाण्यपि वस्तूनि कीटनाशकानि भवन्तीति वैज्ञानिकत्वम्। अनेन बन्धनेन मानवानाम् उपरि सकारात्मकः प्रभावो जायते। मनः कायश्च शुद्धिं प्राप्नुतः। पर्व इदं किमर्थं मन्यते इति जिज्ञासा भवति एव। अत्र अवधेयं यत् नैकानि सन्ति उदाहरणानि येषां माध्यमेन अस्य पौराणिकमहत्त्वं जायते। एकदा देवदानयोश्च मध्ये भीषणयुद्धं सञ्जातम्। तस्मिन् युद्धे स्वस्वामिनः पराभवं विलोकयन्ती इन्द्रपत्नी शची तमाहूय तस्य करमूले रक्षासूत्रबन्धनं कृतवती। तदीय प्रभावात् पराभवमुखे पतन्नपि इन्द्रः विजयश्रियं प्राप्तवान्। एतादृशं महनीयं प्रभावं विज्ञाय जनाः एतदुपाख्यानं च आधारीकृत्य परम्परामिमाम् अचालयन्। तदेव रक्षाबन्धनं कालक्रमानुरोधात् भ्रातृभगिन्यो पर्वरूपेण प्रतिष्ठितं जातम्। सम्प्रति गृहे गृहे आयोज्यते पर्वमिदम्। किञ्च दैत्यराजो बलि प्रसिद्धो दानवीरः आसीत्। देवतावतारेषु पञ्चमो अवतारः। वामनभूतो भगवान् विष्णुः राजानं बलिं रक्षासूत्रबन्धनेन आबध्य पदत्रय परिमितं भुवं दातुं विवशमकरोत्यस्मिन् राज्ञोः बलेः शरीरमपि समाहितम् अभूत्। किन्तु रक्षासूत्रबन्धनेन बली अपि अल्पोऽपि विचलितो न जातः। अतः अस्मिन् रक्षासूत्रमन्त्रे प्रार्थ्यते यत् राजा बलिवत् त्वमपि विचलितो न भवे। यथा येन बद्धो बली राजा दानवेन्द्रो महाबलः तेन त्वां प्रतिबध्नामि रक्षे माचल। सूत्रस्य अस्य नामैव रक्षा। अतः भारते अन्यत्र च भगिन्यः भ्रातॄणां पुरोहिताश्च यजमानस्य रक्षायै रक्षासूत्रं बध्नन्ति। सर्वरोगोपशमनं, सर्वाशुभविनाशकं सकृत्कृतेनाब्दमेकं येन रक्षा कृता भवेत्। अधुना राष्ट्रे श्रावणी पर्व, रक्षाबन्धनं, संस्कृतदिवसश्च इति पर्वत्रिवेणी समायोज्यते। एतादृशानां पर्वाणाम् आयोजनेन संस्कृतेः प्रसारो भवति, बन्धुभावश्च वरिवर्तते। नूनमेव प्रत्येकं जनः श्रावणी पूर्णिमा इति दिनस्य महत्त्वमङ्गीकृत्य पर्वत्रयमाचरेदिति कामये। पूज्य श्रोत्रिय महोदयाः, भवद्भिः आप्लावितेन ज्ञानगङ्गा प्रवाहेण वयम् अनुरञ्जिताः। एतस्मै संवादाय भवद्भिः स्वीयः बहुमूल्यसमयः कल्पितः। तदर्थम् आकाशवाणी पक्षतः पौनः पुन्येन हार्दाः धन्यवादाः, सादरं प्रणामाः, नमो नमः। आकाशवाणी माध्यमेन अस्मद्विचाराः सर्वत्र प्रसारिता भवन्ति इति नूनमेव गौरवास्पदम्। अहं सर्वेषां कार्यकर्तॄणां, सुधीश्रोतॄणां, सुरभारती समुपासकानां च कृते अभिनन्दनपूर्वकं हार्दं धन्यवादं विज्ञापयामि। साधुवादाः धन्यवादाश्च गुरुवर्येभ्यः। अयि देववाणी पिपासवः मित्राणि मम, संस्कृतं तु विस्तारितं प्रसारितं चास्ति।
संस्कृतजगति बहवः कार्यक्रमाः अपि प्रचलन्ति। तर्हि संस्कृत दिग्दर्शन प्रभागेऽपि संस्कृतसम्बद्धाः सूचनाः अस्माभिः श्रोष्यन्ति। अनुभागमेतं सम्पादयति अस्माकं सहकारः पुरुषोत्तम शर्मा। अन्ताराष्ट्रिय संस्कृत दिवसम् अवलम्ब्य जगति सर्वत्र संस्कृत सप्ताहस्य आचरणं भविष्यति। ऐषमः संस्कृत सप्ताहः सोमवासरात् आरप्स्यते। सितम्बर मासस्य तृतीये दिने संस्कृत सप्ताहस्य पूर्तिः भविष्यति। केन्द्रीय संस्कृत विश्वविद्यालयेन देववाणी परिषदा पीजीडीएवी सान्य महाविद्यालयस्य संस्कृत विभागेन च नवदिल्ल्याम् अगस्त 26 राष्ट्रिया संगोष्ठी आयोज्यते। अस्यां संगोष्ठ्यां संस्कृत साहित्ये पद्मश्री रमाकान्त शुक्लस्य अवदानमिति विषये चर्चा भविष्यति। केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रयागराजस्थे गंगानाथ झा परिसरे 15 दिवसीया संस्कृत भाषा शिक्षण कार्यशाला आयोज्यते। एषा कार्यशाला प्रतिदिनं सायं 4 सार्ध 5 यावत् भवति। कार्यशालायाः सम्पूर्तिः सितम्बर मासस्य 12 दिने भविष्यति। जगद्गुरु रामानन्दाचार्य राजस्थान संस्कृत विश्वविद्यालयेन प्रवेशाय अन्तिमा अवधिः समेधिता अस्ति। अभ्यर्थिनः अगस्त मासस्य 31 दिनाङ्कं यावत् आवेदनं कर्तुं शक्नुवन्ति। धन्यवादाः भवते। बालानां ज्ञानोत्सर्जनाय प्रस्तूयते साम्प्रतं बालवल्लरी प्रभागः। प्रभागस्य प्रस्तुतीकरणाय आह्वयामि मम सहयोगिनीं साधना शर्मणम्। आयान्तु श्रूयन्ताम्। बालाः, अद्य अहम् एकां प्रहेलिकां पृच्छामि। कृष्णमुखी न मार्जारी, द्विजिह्वा न च सर्पिणी, पंचभर्ता न पांचाली, यो जानाति स पंडितः। पुनः पृच्छामि। कृष्णमुखी न मार्जारी, द्विजिह्वा न च सर्पिणी, पंचभर्ता न पांचाली, यो जानाति स पंडितः। उत्तरमस्ति कलमम्। साधुवादाः भवत्यै। भाषा संस्कृति स्वरूपा वर्तते। विभिन्नासु भाषासु एव एकता दरीदृश्यते। भावनायां परिवर्तनं नास्ति, केवलं भाषासु एव। भाषाणाम् आधारं संस्कृतम् एव भवन्तः जानन्ति। अस्तु, आगच्छन्तु श्रोष्यामः एक भारत श्रेष्ठ भारत अनुभागः, यः सम्पाद्यते सहयोगिनया मुदिता वेतालेन। प्रथमं वाक्यमस्ति श्रावण मासस्य पूर्णिमायां संस्कृत दिवसः आमान्यते। पहला वाक्य है श्रावण मास की पूर्णिमा को संस्कृत दिवस मनाया जाता है। नेपाली में साउन महीना को पूर्णिमा का दिन संस्कृत दिवस मनाइन्छ। द्वितीयं वाक्यमस्ति अस्मिन् दिने जगति विविधाः संस्कृत कार्यक्रमाः आयोज्यन्ते। दूसरा वाक्य है इस दिन विश्व में अनेक संस्कृत कार्यक्रम आयोजित होते हैं। नेपाली में यस दिन विश्वमा अनेकौ संस्कृत कार्यक्रमहरू आयोजित गरिन्छ। तृतीयं वाक्यमस्ति आकाशवाण्याम् अपि संस्कृत दिवसे कार्यक्रमाः भवन्ति। तीसरा वाक्य है आकाशवाणी में भी संस्कृत दिवस को कार्यक्रम आयोजित होते हैं। नेपाली में आकाशवाणीमा पनि संस्कृत दिवसमा कार्यक्रमहरू आयोजित हुन्छन्। चतुर्थं वाक्यमस्ति श्रावण पूर्णिमायाम् एव रक्षा बंधन पर्व आचर्यते। चौथा वाक्य है श्रावण पूर्णिमा के दिन ही रक्षा बंधन पर्व मनाया जाता है। नेपाली में साउने पूर्णिमा का दिन रक्षा बंधन पर्व मनाइन्छ। पंचमं वाक्यमस्ति सर्वेभ्यः श्रोतृभ्यः आकाशवाण्याः पक्षतः संस्कृत दिनस्य रक्षा बंधनस्य च शुभाशयाः। पांचवा वाक्य है सभी श्रोताओं को आकाशवाणी की ओर से संस्कृत दिवस और रक्षा बंधन की शुभकामनाएं। नेपाली में सबै श्रोतागणहरूलाई आकाशवाणी को पक्षबाट संस्कृत दिवस र रक्षा बंधन पर्व को शुभकामना। धन्यवादाः। उचितं प्रतिपादितं भवत्या। श्रोतारः, साम्प्रतं कालोऽयं समायातः अवसानस्य। अग्रिमे नूतने अङ्के पुनः आगमिष्यामः। तावत्पर्यन्तं भवद्भ्यः संस्कृत दिवसस्य शुभकामनाः, अभिनन्दनानि च। जयतु संस्कृतम्।
जयतु भारतम्।